प्रातस्परामि ललितावधनारविन्दम् बिम्बाधरम् मृदुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्धस्मितम् मृदुमदोज्ज्वलपालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्ली रत्नाङ्गुलीलसदङ्गुलिपल्लवाढ्य माणिक्यहेमवलयाङ्गदशोभमानम् पुण्ड्रेक्षुचापकुसुमेषु सुनिर्दधानम् प्रातर्नमामि ललिताम् चरणारविन्द भक्तेष्टदाननिरतम् भव सिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशम् ध्वज सुदर्शन लाञ्छनाढ्याम् प्रातस्तुते परशिवम् ललिता भवानी त्रय्यन्ति वेज्य विभवाम् करुणालनवाद्याम् विश्वस्य सृष्टिविलयस्थिति हेतुभूतम् विश्वेश्वरी निगमवाङ्मनसातिधूरम् प्रातर्वदामि ललिताम् तव पुण्यनाम कामेश्वरेति कमलेति माहेश्वरेति श्रीश्याम् भवेति जगताम् जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यश्लोकपञ्चकमिदम् ललिताम्बिकाय सौभाग्यदम् सुललितम् पठन्ति प्रभाते तस्मै ददाति ललिता जटिति प्रसन्ना विद्याम् श्रियम् विमलसौख्यमनन्तकीर्तिम् प्रातस्परामि ललितावधनारविन्दम् बिम्बाधरम् मृदुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्धस्मितम् मृदुमदोज्ज्वलपालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्ली रत्नाङ्गुलीलसदङ्गुलिपल्लवाढ्य माणिक्यहेमवलयाङ्गदशोभमानम् पुण्ड्रेक्षुचापकुसुमेषु सुनिर्दधानम् प्रातर्नमामि ललिताम् चरणारविन्द भक्तेष्टदाननिरतम् भव सिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशम् ध्वज सुदर्शन लाञ्छनाढ्याम् प्रातस्तुते परशिवम् ललिता भवानी त्रय्यन्ति वेज्य विभवाम् करुणालनवाद्याम् विश्वस्य सृष्टिविलयस्थिति हेतुभूतम् विश्वेश्वरी निगमवाङ्मनसातिधूरम् प्रातर्वदामि ललिताम् तव पुण्यनाम कामेश्वरेति कमलेति माहेश्वरेति श्रीश्याम् भवेति जगताम् जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यश्लोकपञ्चकमिदम् ललिताम्बिकाय सौभाग्यदम् सुललितम् पठन्ति प्रभाते तस्मै ददाति ललिता जटिति प्रसन्ना विद्याम् श्रियम् विमलसौख्यमनन्तकीर्तिम् प्रातस्परामि ललितावधनारविन्दम् बिम्बाधरम् मृदुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्धस्मितम् मृदुमदोज्ज्वलपालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्ली रत्नाङ्गुलीलसदङ्गुलिपल्लवाढ्य माणिक्यहेमवलयाङ्गदशोभमानम् पुण्ड्रेक्षुचापकुसुमेषु सुनिर्दधानम् प्रातर्नमामि ललिताम् चरणारविन्द भक्तेष्टदाननिरतम् भव सिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशम् ध्वज सुदर्शन लाञ्छनाढ्याम् प्रातस्तुते परशिवम् ललिता भवानी त्रय्यन्ति वेज्य विभवाम् करुणालनवाद्याम् विश्वस्य सृष्टिविलयस्थिति हेतुभूतम् विश्वेश्वरी निगमवाङ्मनसातिधूरम् प्रातर्वदामि ललिताम् तव पुण्यनाम कामेश्वरेति कमलेति माहेश्वरेति श्रीश्याम् भवेति जगताम् जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यश्लोकपञ्चकमिदम् ललिताम्बिकाय सौभाग्यदम् सुललितम् पठन्ति प्रभाते तस्मै ददाति ललिता जटिति प्रसन्ना विद्याम् श्रियम् विमलसौख्यमनन्तकीर्तिम् प्रातस्परामि ललितावधनारविन्दम् बिम्बाधरम् मृदुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्धस्मितम् मृदुमदोज्ज्वलपालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्ली रत्नाङ्गुलीलसदङ्गुलिपल्लवाढ्य माणिक्यहेमवलयाङ्गदशोभमानम् पुण्ड्रेक्षुचापकुसुमेषु सुनिर्दधानम् प्रातर्नमामि ललिताम् चरणारविन्द भक्तेष्टदाननिरतम् भव सिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशम् ध्वज सुदर्शन लाञ्छनाढ्याम् प्रातस्तुते परशिवम् ललिता भवानी त्रय्यन्ति वेज्य विभवाम् करुणालनवाद्याम् विश्वस्य सृष्टिविलयस्थिति हेतुभूतम् विश्वेश्वरी निगमवाङ्मनसातिधूरम् प्रातर्वदामि ललिताम् तव पुण्यनाम कामेश्वरेति कमलेति माहेश्वरेति श्रीश्याम् भवेति जगताम् जननी परेति वाग्देवतेति वचसा
त्रिपुरेश्वरेति यश्लोकपञ्चकमिदम् ललिताम्बिकाय सौभाग्यदम् सुललितम् पठन्ति प्रभाते तस्मै ददाति ललिता जटिति प्रसन्ना विद्याम् श्रियम् विमलसौख्यमनन्तकीर्तिम् प्रातः स्मरामि ललितावधनारविन्दम् बिम्बाधरम् मृदुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्दस्मितम् मृदुमदोज्ज्वलपालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्ली रत्नाङ्गुलीलसदङ्गुलिपल्लवाढ्य माणिक्यहेमवलयाङ्गदशोभमानम् पुण्ड्रेक्षुचापकुसुमेषु सुनिर्दधानम् प्रातर्नमामि ललिताम् चरणारविन्द भक्तेष्टदाननिरतम् भव सिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशम् ध्वज सुदर्शन लाञ्छनाढ्याम् प्रातस्तुते परशिवम् ललिता भवानी त्रय्यन्ति वेद्य विभवाम् करुणालनवाद्याम् विश्वस्य सृष्टिविलयस्थिति हेतुभूतम् विश्वेश्वरी निगमवाङ्मनसातिधूरम् प्रातर्वदामि ललिताम् तव पुण्यनाम कामेश्वरेति कमलेति माहेश्वरेति श्रीशाम् भवेति जगताम् जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरेति यश्लोकपञ्चकमिदम् ललिताम्बिकाय सौभाग्यदम् सुललितम् पठन्ति